हरे नमः गुरुवैरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकं 22 अजामिलमोक्षम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपदान् गृहाश्रमे पुरोर्गिरागाननमेत्य दृष्टवान् सदृष्टशीलां कुलडामताकुलां स्वतः प्रशान्तोऽपि ददाहृताशयः स्वधर्ममुत्सृज्य दया समारमन् अधर्मकारी दशमी भवन् पुनर्ददौ भवन्नामयुते सुते रतिं स मृत्युकाले यमराजकिङ्करान् भयङ्करां श्रीनभिरक्षयन् भिया पुरामनाकस्मृतिवासनाबलात् जुहावनारायणनामकं सुतं दुराशस्यापि तथा ध्वनिर्गत त्वदीयनामाक्षरमात्रवैभवान् पुरो बिभेतुर्भवदीयपार्षदाश् स दुर्भुजाः पीतपडा मनोहराः अमुं च सम्भाष्य विकर्षदो भडान् विमुञ्चदेत्यारुरुदुर्बलाधमे निवारिदास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि गतं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवातृषाम् इति प्रभो त्वत्पुरुषापपाशिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवादुनिकृन्तति द्वयी इति प्रभो त्वत्पुरुषापपाशिरे अनेन भोजन्मसहस्रकोटिभिः कृतेषु पापेष्वभिनिष्कृतिः कृता यदग्रहीणामभयाकुलो हरे इति प्रभो त्वत्पुरुषापभाषिरे नृणाबुदत्याभिमुकुन्तकीर्तनं दहत्य गौकान् महिमास्य दातृशः यदाग्निर्वेदांसि यदौषधं कदा इति प्रभो त्वत्पुरुषापभाषिरे इदिरिधैर्याम्यपडैरभाश्रुते भवद्भटानां च गणेधिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्राभिभवद्भटैरसौ स्वकिङ्करावेदनसङ्गितो यमः त्वतङ्कृभक्तेषु न गम्यधामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः स देववातालयनाथ पाहि माम् श्रीहरये नमः गुरुवैरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।